नमो नमः। अहम् अधुना दैवी संपद विमोक्षाय इति विषय पर किंचित् वक्तुं कामः। एकस्यां कवितायां अनेके सद्गुणाः वर्णिताः सन्ति। एते सद्गुणाः मनुष्याय दैवी संपदं प्रदास्यति इति चिन्तया अहम् किमपि वक्तुं इच्छामि। यस्मिन् मनुष्ये स्वाभिमानः भवति, मानः भवति, स्वाभिमानः भवति, सद्भावः भवति, दीनता न भवति, उदारता भवति, यः मुदितमना भवति, यः मिथ्या न कथयति, यः सन्मार्गम् अनुसरति, यः अनाथं पालयति, यः जननी जनकविहीनं पालयति, यः तनयं पाठयति तनयाङ्गपि पाठयति, यः सुगुणान् शिक्षति दुर्गुणान् वारयति, यः उपकारं करोति यः उद्धारं करोति, यः भारम् अपनयति यः अपकारं कदापि न करोति, यः मादकवस्तु कदापि न पिबति, यः दुर्व्यसनं कदापि न करोति, यः समयं कदापि वृथा न व्ययं करोति, यः निजकार्यं निर्भयतापूर्वकं करोति, सः दैवी संपद प्राप्तये योग्यः भवति। अस्माभिः अस्मिन् संदर्भे एकं गीतं अपि श्रोतव्यं यत् अस्मिन् विषये एव कथयति। अनुशासनम् मा कुरु दर्पं मा कुरु गर्वं मा भव मानी मानय सर्वं मा भज दैन्यं मा भज शोकं मुदितमना भव मोदयलोकं मा वद मिथ्या मा वद व्यर्थं न चल कुमार्गे न कुरु अनर्थं पाहि अनाथं पालय दीनं लालय जननी जनकविहीनं तनयं पाठय तनयं पाठय शिक्षय सुगुणं दुर्गुणं वारय कुरुपकारं कुरुद्धारं अपनय भारं त्यज अपकारं मा पिब मादक वस्तु अपेयं मा भज दुर्व्यसनं परिहेयं मानय फलमपि व्यर्थ समयं कुरु सकलं निज कार्यं सभयं। तत्र अनेके सद्गुणाः वर्णिताः सन्ति। एते सद्गुणाः अस्माकं दैवीसम्पद्विकसनाय एव सहायकाः भविष्यन्ति इति। एवं भवतु, सर्वैः सद्गुणाः एव अनुकरणीयाः भवन्तु। सर्वे सन्मार्गम् आश्रित्य सदाचारिणः भवेयुः इति। नमो नमः।